अथ तन्त्रोक्तं देवीसूक्तं। नमो देव्यै महादेव्यै शिवायै सततं नमः। नमः प्रकृत्यै भद्रायै नियताः प्रणताः स्मतां। रौद्रायै नमो नित्याय गौर्यै धात्र्यै नमो नमः। ज्योत्स्नायै चेन्दुरूपिण्यै सुखायै सततं नमः। कल्याणै प्रणतां हृदे हृदे कृमो नमो नमः। नेत्रतै भूभृतां लक्ष्मै सर्वाणै ते नमो नमः। दुर्गायै दुर्पारायै सारायै सर्वकारिण्यै ख्यातै तथैव कृष्णाय धूम्राय सतं नमः। अतिसौम्य अतिरुद्राय नता तस्यै नमो नमः। नमो जगत्पष्टिथाभ्यै देवी कृते नमो नमः। या देवी सर्वभूतेषु विष्णुमायाति शब्दिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु चेतनेत्यभिधीयते नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु प्रीतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। इन्द्रियाणां धिष्ठात्री भूतानां चाकुलेषु या भूतेषु सत्तं तस्य व्याप्तिदेवे नमो नमः। चितिरूपेण या कृतत्सर्वमेतद्व्यापि स्थिता जगत् नमस्तस्यै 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 नमो नमः। स्तुता सर्वैः भीष्टसंश्रया तथा सुरेन्द्रेण दिनेषु सुयेविता करोतु सा नः शुभेदेश्वरी शुभानि भद्रान् विहन्तु चापदः। या सम्प्रदं च उद्धतत्यतापितय रश्माभिरीचा च सुरैर्नमस्यते या च स्मृता तत्सनमेव हन्ति नः सर्वापदो भक्तिविनम्रमूर्तिभिः। सर्वम् ॐ तत्सत्। सर्वमङ्गलमाङ्गल्ये शिवे सर्वासाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमस्तुते। सर्वादा विनिर्मुक्तो धन्यदान श्रुतान्ता मनुष्यो मत्प्रसादेन भविष्यति न संशय।